प्रदोषपूजास्तोत्रं ब्रह्मा शिवार्चनविधिं विधिभिर्विदित्वा भक्त्या प्रदोषसमये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पञ्चाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिताभिरभङ्गुरार्थैः प्रस्तौति शङ्करपदाम्बुजपूजनञ्च कृत्वा प्रदोषसमये स्वमराङ्गनाभिः कृत्वा प्रदोषसमये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा देवस्तावदुमासहायचरणाम्भोजं प्रदोषे मुहुर्विल्वाद्यैः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः तत्पूजाविरताः कदापि न भवन्त्येवामृता स्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणी गणनाथ नाथ चरणाम्भोजार्चनानादरः सायङ्कालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टकोटिघटितान् न जारोपजारोद्भवान् मन्ये मुं पुरुषाधमं नरखरं दुर्वीर्यपातोद्भवम् पापिष्ठातिवरिष्ठमयपकुलस्त्रीयोनिगन्धोन्मुखं यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तराव्यापृतः आराधनसाधनादिविमुखो भूभाररूपः परम् तद्वंसः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्डप्रलयैः प्रदोषसमये यः शङ्करानर्चकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी सुनकजा जातापि सारासभैः ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तानसमृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवाद्यभ्युच्चयः सन्ततं तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादरब् व्यवहारैर्हरशङ्करस्मरहर त्राहीत्यमन्दोत्सवः सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपनैः। बिल्वैरप्यमलैरमन्दविलसद्गन्धैरमरन्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः। सत्सङ्गैर्दिनयापनं भवतु मे यः सायमीशार्चनं। ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः। जिह्वा शङ्करनामरूपसुसुधा पुरादरास्वादन व्यासक्ता शिवलिङ्गपूजनमहोत्साहस्य सायं मुहुः। वासः स्यान्मम तस्य मन्दिरवरे यः सायमीशार्चना। नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतीक्षणमपि श्रीमन्विरूपाक्षमां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत्। पातालेऽप्युगरेश्वरप्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयाः सायं वधूसंयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैरमन्दैरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहं सायङ्कालशिवार्चनस्य महिमा केनापि न ज्ञायते। तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमुपेत्य गर्भजनितक्लेशं च सम्प्राप्यते। संसारार्णवमज्जनैरनुदिनं तिष्ठन्ति बम्बारवैः लोके शाङ्करसङ्गतिः खलु सदा सायं शिवाराधना। ध्यानाय प्रभवत्यवश्यमसकृत् तत्सङ्गतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवहाधारः सुराराधितः। पादाम्बुजपूजनेन भगवान् बालेक्षणस्तुष्यति। आकल्पं यदि धर्मकोटिभिरहो रात्रं च यो नीयताम्। किं तैः सायमुमा सहाय चरणाम्भोजार्चनं चेद्भवेत्। पातिव्रत्यसमं खलु व्रतमिदं त्यागेस्य किं दुर्भगो। न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम्। सायङ्कालशिवार्चनेन भगवान् तुष्टो यथा शङ्करः। तद्वन्नान्यविशेषकारनियमाचारैः सा तुष्यत्यपि। तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत्। पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि। ब्रह्मा शिवार्चनविधिं विधिभिर्विदित्वा भक्त्या प्रदोषसमये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पञ्चाक्षराणि शिवनाममनोहराणि। वाणी च वाग्भिरमिताभिरभङ्गुरार्थैः। प्रस्तौति शङ्करपदाम्बुजपूजनञ्च कृत्वा प्रदोषसमये स्वमराङ्गनाभिः कृत्वा प्रदोषसमये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा। देवस्तावदुमासहायचरणाम्भोजं प्रदोषे मुहुर्विल्वाद्यैः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः। तत्पूजाविरताः कदापि न भवन्त्येवामृतास्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले। कः प्राणी गणनाथ नाथ चरणाम्भोजार्चनानादरः सायङ्कालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टकोटिघटितान् न जारोपजारोद्भवान्। मन्ये मुं पुरुषाधमं नरखरं दुर्वीर्यपातोद्भवं पापिष्ठातिवरिष्ठमयपकुलस्त्रीयोनिगन्धोन्मुखं यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तराव्यापृतः आराधनसाधनादिविमुखो भूभाररूपः परम्। तद्वंसः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्डप्रलयैः प्रदोषसमये यः शङ्करानर्चकः। तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माताव्यभिचारिणी सुनकजा जातापि सारासभैः। ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी तत्सोदरो ब्राह्मणः। तत्सन्तानसमृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवाद्यभ्युच्चयः सन्ततम्। तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः। नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादरब् व्यवहारैर्हरशङ्करस्मरहर त्राहीत्यमन्दोत्सवः। सङ्गस्तेन ममास्तु सन्ततमुमा कान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपनैः। बिल्वैरप्यमलैरमन्दविलसद्गन्धैरमरन्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः। सत्सङ्गैर्दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वा नन्दघनो विभूतिकवचो। रुद्राक्षभूषोत्सवः। जिह्वा शङ्करनामरूपसुसुधा पुरादरा स्वादन व्यासक्ता शिवलिङ्गपूजनमहोत्साहस्य सायं मुहुः। वासः स्यान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः। रुद्राक्षाभरणः प्रतीक्षणमपि श्रीमन्विरूपाक्षमां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत्। पातालेऽप्युगरेश्वरप्रभृतयः श्रीहाटकेशार्चनम् सायं सन्ततमेव शान्तहृदयाः सायं वधूसंयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैरमन्दैरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहम् सायङ्कालशिवार्चनस्य महिमा केनापि न ज्ञायते। तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमुपेत्य गर्भजनितक्लेशं च सम्प्राप्यते। संसारार्णवमज्जनैरनुदिनं तिष्ठन्ति बम्बारवैः लोके शाङ्करसङ्गतिः खलु सदा सायं शिवाराधना। ध्यानाय प्रभवत्यवश्यमसकृत् तत्सङ्गतेस्तत्फलम् सायस्यास्ति स एव भाग्यनिवहाधारः सुराराधितः। पादाम्बुजपूजनेन भगवान् बालेक्षणस्तुष्यति। आकल्पं यदि धर्मकोटिभिरहो रात्रं च यो नीयताम्। किं तैः सायमुमा सहाय चरणाम्भोजार्चनं चेद्भवेत्। पातिव्रत्यसमं खलु व्रतमिदं त्यागेस्य किं दुर्भगो। न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम्। सायङ्कालशिवार्चनेन भगवान् तुष्टो यथा शङ्करः। तद्वन्नान्यविशेषकारनियमाचारैः सा तुष्यत्यपि। तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत्। पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि। ब्रह्मा शिवार्चनविधिं विधिभिर्विदित्वा भक्त्या प्रदोषसमये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पञ्चाक्षराणि शिवनाममनोहराणि। वाणी च वाग्भिरमिताभिरभङ्गुरार्थैः प्रस्तौति शङ्करपदाम्बुजपूजनं च। कृत्वा प्रदोषसमये स्वमराङ्गनाभिः कृत्वा प्रदोषसमये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा। देवस्तावदुमासहायचरणाम्भोजं प्रदोषे मुहुर्विल्वाद्यैः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः। तत्पूजाविरताः कदापि न भवन्त्येवामृता स्वादने। को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले। कः प्राणी गणनाथ नाथ चरणाम्भोजार्चनानादरः। सायङ्कालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च। त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टकोटिघटितान् न जारोपजारोद्भवान्। मन्ये मुं पुरुषाधमं नरखरं दुर्वीर्यपातोद्भवम्। पापिष्ठातिवरिष्ठमयपकुलस्त्रीयो निगन्धोन्मुखं। यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तराव्यापृतः। आराधनसाधनादिविमुखो भूभाररूपः परम्। तद्वंसः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना। ब्रह्माण्डप्रलयैः प्रदोषसमये यः शङ्करानर्चकः। तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः। तन्माताव्यभिचारिणी सुनकजा जातापि सारासभैः। ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः। तत्तातः सुकृती सती च जननी तत्सोदरो ब्राह्मणः। तत्सन्तानसमृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा। सन्तोषैर्धनधान्यदारविभवाद्यभ्युच्चयः सन्ततम्। तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा। यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः। नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादरब्। व्यवहारैर्हरशङ्करस्मरहर त्राहीत्यमन्दोत्सवः। सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः। क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपनैः। बिल्वैरप्यमलैरमन्दविलसद्गन्धैरमरन्दान्वितैः। कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः। सत्सङ्गैर्दिनयापनं भवतु मे यः सायमीशार्चनं। ध्यात्वा नन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः। जिह्वा शङ्करनामरूपसुसुधा पुरादरा स्वादन। व्यासक्ता शिवलिङ्गपूजनमहोत्साहस्य सायं मुहुः। वासः स्यान्मम तस्य मन्दिरवरे यः सायमी सार्चना। नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतीक्षणमपि श्रीमन्विरूपाक्षमां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत्। पातालेऽप्युगरेश्वरप्रभृतयः श्रीहाटके सार्चनं सायं सन्ततमेव शान्तहृदयाः सायं वधूसंयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैरमन्दैरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहं सायङ्कालशिवार्चनस्य महिमा केनापि न ज्ञायते। तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमुपेत्य गर्भजनितक्लेशं च सम्प्राप्यते। संसारार्णवमज्जनैरनुदिनं तिष्ठन्ति बम्बारवैः लोके शाङ्करसङ्गतिः खलु सदा सायं शिवाराधना। ध्यानाय प्रभवत्यवश्यमसकृत् तत्सङ्गतेस्तत्फलं सा यस्यास्ति स एव भाग्यनिवहाधारः सुराराधितः। पादाम्बुजपूजनेन भगवान् बालेक्षणस्तुष्यति। आकल्पं यदि धर्मकोटिभिरहो रात्रं च यो नीयताम्। किं तैः सायमुमा सहाय चरणाम्भोजार्चनं चेद्भवेत्। पातिव्रत्यसमं खलु व्रतमिदं त्यागेस्य किं दुर्भगो। न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम्। सायङ्कालशिवार्चनेन भगवान् तुष्टो यथा शङ्करः। तद्वन्नान्यविशेषकारनियमाचारैः सा तुष्यत्यपि। तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत्। पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि। ब्रह्मा शिवार्चनविधिं विधिभिर्विदित्वा भक्त्या प्रदोषसमये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पञ्चाक्षराणि शिवनाम मनोहराणि। वाणी च वाग्भिरमिताभिरभङ्गुरार्थैः प्रस्तौति शङ्करपदाम्बुजपूजनं च। कृत्वा प्रदोषसमये स्वमराङ्गनाभिः कृत्वा प्रदोषसमये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा। देवस्तावदुमा सहाय चरणाम्भोजं प्रदोषे मुहुर्विल्वाद्यैः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः। तत्पूजाविरताः कदापि न भवन्तेवामृतास्वादने। को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले। कः प्राणी गणनाथ नाथ चरणाम्भोजार्चनानादरः। सायङ्कालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च। त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान्। दुर्वीर्यान् दुरदृष्टकोटिघटितान् न जारोपजारोद्भवान्। मन्ये मुं पुरुषाधमं नरखरं दुर्वीर्यपातोद्भवम्। पापिष्ठातिवरिष्ठमयपकुलस्त्रीयोनिगन्धोन्मुखं। यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तराव्यापृतः। आराधनसाधनादिविमुखो भूभाररूपः परम्। तद्वंसः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना। ब्रह्माण्डप्रलयैः प्रदोषसमये यः शङ्करानर्चकः। तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः। तन्माता व्यभिचारिणी सुनकजा जातापि सारासभैः। ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः। तत्तातः सुकृती सती च जननी तत्सोदरो ब्राह्मणः। तत्सन्तानसमृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा। सन्तोषैर्धनधान्यदारविभवाद्यभ्युच्चयः सन्ततम्। तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा। यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः। नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादरब्। व्यवहारैर्हरशङ्करस्मरहर त्राहीत्यमन्दोत्सवः। सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः। क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपनैः। बिल्वैरप्यमलैरमन्दविलसद्गन्धैरमरन्दान्वितैः। कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः। सत्सङ्गैर्दिनयापनं भवतु मे यः सायमीशार्चनं। ध्यात्वा नन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः। जिह्वा शङ्करनामरूपसुसुधा पुरादरास्वादन। व्यासक्ता शिवलिङ्गपूजनमहोत्साहस्य सायं मुहुः। वासः स्यान्मम तस्य मन्दिरवरे यः सायमीशार्चना। नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः। रुद्राक्षाभरणः प्रतीक्षणमपि श्रीमन्विरूपाक्षमां। रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत्। पातालेऽप्युगरेश्वरप्रभृतयः श्रीहाटके सार्चनं सायं सन्ततमेव शान्तहृदयाः सायं वधूसंयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैरमन्दैरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहं सायङ्कालशिवार्चनस्य महिमा केनापि न ज्ञायते। तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमुपेत्य गर्भजनितक्लेशं च सम्प्राप्यते। संसारार्णवमज्जनैरनुदिनं तिष्ठन्ति बम्बारवैः लोके शाङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत् तत्सङ्गतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवहाधारः सुराराधितः। पादाम्बुजपूजनेन भगवान् बालेक्षणस्तुष्यति। आकल्पं यदि धर्मकोटिभिरहो रात्रं च यो नीयताम् किं तैः सायमुमा सहाय चरणाम्भोजार्चनं चेद्भवेत्। पातिव्रत्यसमं खलु व्रतमिदं त्यागेस्य किं दुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम्। सायङ्कालशिवार्चनेन भगवान् तुष्टो यथा शङ्करः तद्वन्नान्यविशेषकारनियमाचारैः सा तुष्यत्यपि। तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत्। पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि। ब्रह्मा शिवार्चनविधिं विधिभिर्विदित्वा भक्त्या प्रदोषसमये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पञ्चाक्षराणि शिवनाममनोहराणि। वाणी च वाग्भिरमिताभिरभङ्गुरार्थैः प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमये स्वमराङ्गनाभिः कृत्वा प्रदोषसमये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा। देवस्तावदुमा सहाय चरणाम्भोजं प्रदोषे मुहुर्विल्वाद्यैः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः। तत्पूजाविरताः कदापि न भवन्तेवामृता स्वादने। को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले। कः प्राणी गणनाथ नाथ चरणाम्भोजार्चनानादरः सायङ्कालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च। त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टकोटिघटितान् न जारोपजारोद्भवान् मन्ये मुं पुरुषाधमं नरखरं दुर्वीर्यपातोद्भवम् पापिष्ठातिवरिष्ठमयपकुलस्त्रीयोनिगन्धोन्मुखं यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तराव्यापृतः आराधनसाधनादिविमुखो भूभाररूपः परम् तद्वंसः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्डप्रलयैः प्रदोषसमये यः शङ्करानर्चकः। तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी सुनकजा जातापि सारासभैः ब्रह्माण्डानि पुनाति शङ्करपरः शायं शिवाराधकः तत्तातः सुकृती सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तानसमृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवाद्यभ्युच्चयः सन्ततम् तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादरब् व्यवहारैर्हरशङ्करस्मरहर त्राहीत्यमन्दोत्सवः सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपनैः बिल्वैरप्यमलैरमन्दविलसद्गन्धैरमरन्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गैर्दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वा नन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः। जिह्वा शङ्करनामरूपसुसुधा पुरादरा स्वादन व्यासक्ता शिवलिङ्गपूजनमहोत्साहस्य सायं मुहुः वासः स्यान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतीक्षणमपि श्रीमन्विरूपाक्षमां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत् पातालेऽप्युगरेश्वरप्रभृतयः श्रीहाटकेशार्चनम् शायं सन्ततमेव शान्तहृदयाः शायं वधूसंयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैरमन्दैरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहम्। सायङ्कालशिवार्चनस्य महिमा केनापि न ज्ञायते। तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमुपेत्य गर्भजनितक्लेशं च सम्प्राप्यते। संसारार्णवमज्जनैरनुदिनं तिष्ठन्ति बम्बारवै। लोके शाङ्करसङ्गतिः खलु सदा सायं शिवाराधना। ध्यानाय प्रभवत्यवश्यमसकृत् तत्सङ्गतेस्तत्फलं सा यस्यास्ति स एव भाग्यनिवहाधारः सुराराधितः। पादाम्बुजपूजनेन भगवान् बालेक्षणस्तुष्यति। आकल्पं यदि धर्मकोटिभिरहो रात्रं च यो नीयताम्। किं तैः सायमुमा सहाय चरणाम्भोजार्चनं चेद्भवेत्। पातिव्रत्यसमं खलु व्रतमिदं त्यागेस्य किं दुर्भगो। न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम्। सायङ्कालशिवार्चनेन भगवान् तुष्टो यथा शङ्करः। तद्वन्नान्यविशेषकारनियमाचारैः सा तुष्यत्यपि। तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत्। पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि। श्री शिवरहस्यांतर्गते प्रदोष पूजा महिमा वर्णनम संपूर्णम। गुरु प्रदोष के दिन इस स्तोत्र का पाठ करने से भगवान शंकर जी प्रसन्न होकर सुख शांति सौभाग्य धन धान्य से घर को प्रफुल्लित कर देते हैं। आप इसका पाठ अवश्य श्रवण करें और हमारे चैनल को भी सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। आगामी वीडियो की सूचना पाने के लिए बेल आइकन के बटन को दबाना ना भूलें। जय श्री राम, हर हर महादेव।